ओम नमो भगवते वासुदेवाय। अथ पंचमोऽध्यायः। मैत्रेय उवाच भवो भवान्यानिधनं प्रजापतेः असत्कृताया अवगम्य नारदात् स्वपार्षदसैन्यं च तदध्वरर्भुभिः विद्रावितं क्रोधमपारमादधे। क्रुद्धः सुदष्टोष्ठपुटः सधूर्जटिर्जटां तडिद्वह्नि सटोग्ररोचिषम् उत्कृत्य रुद्रः सहसोत्थितो हसन् गम्भीरनादो विससर्जतां भुवि। ततोतिकायस्तनुवास्पृशन् दिवं सहस्रबाहुर्घनरुक् त्रिसूर्यदृक् कराळदमिष्ट्रोज्ज्वलदग्निमूर्धजः कपालमाली विविधोद्यतायुधः। तं किं करोमीति गृणन्तमाः बद्धाञ्जलिं भगवान् भूतनाथ। दक्षं सयज्ञं जहिमद्भटानां त्वमग्रणी रुद्रभटांशको मे। आज्ञप्त एवं कुपितेन मन्युना स देवदेवं परिचक्रमे विभुं। मेने तदात्मानमसङ्गरं हसा महीयसां तात सहस्रहिष्णुम्। अन्वीयमानः स तु रुद्रपार्षदैः भृशं नदद्भिः व्यनदत्सुभैरवम्। उद्यम्य शूलं जगदन्तकान्तकं सप्राद्रवदघोषणभूषणाङ्घ्रिः। अथर्त्विजो यजमानः सदस्याः ककुभ्युदीच्यां प्रसमीक्ष्य रेणुं। तमः किमेतत् कुत एतद्रजोऽभूत् इति द्विजा द्विजपत्न्यश्च दध्युः। वातानवान्ति न हि सन्ति दस्यवः प्राचीनबर्हिर्जीवति होग्रदण्डः। गावो न काल्यन्त इदं कुतो रजो लोकोऽधुना किं प्रलयाय कल्पते। प्रसूतिमिश्राः स्त्रिय उद्विग्नचित्ता ऊचुर्विपाको वृजिनस्यैष तस्य। यत्पश्यन्तीनां दुहितॄणां प्रजेशः सुतां सतीमवदध्यावनागाम्। यस्त्वन्तकाले व्युक्तजटाकलापः स्वशूलसूच्यर्पितदिग्गजेन्द्रः। विदत्य नृत्यत्युदितास्त्रदोर्ध्वजान् उच्चाट्टहासः तनयित्नुभिन्नदिक्। अमर्षयित्वा तमसह्य तेजसं मन्युप्लुतं दुर्विषहं भृगुट्या कराळदमिष्ट्राभिरुदस्तभागणं स्यात् स्वस्ति किं कोपयतो विधातुः। बह्वेवमुद्विग्नदृशोच्यमाने जनेन दक्षस्य मुहुर्महात्मनः उत्पेदुरुत्पाततमाः सहस्रशो भयावः। दिवि भूमौ च पद्यक तावत्सरुद्रानुचरेर्मखो महान्नानायुधैः वामनकैरुदायुधैः पिङ्गैः पिशङ्गैः मकरोदराननैः पर्याद्रवद्भिः विदुरान्वरुध्यत। केचिद्बभञ्जुः प्राग्वंशं पत्नीशालां तथा परे सद आग्नीध्रशालां च तद्विहारं महानसं। रुरुजुः यज्ञपात्राणि तथैके अग्नीननाशयन् कुण्डेष्वमूत्रयन् केचित् बिभिदुर्वेदिमेखलाः अबाधन्द मुनीनन्य एके पत्नीरतर्जयन् अपरे जगृहृद्देवान् प्रत्यासन्नान् पलायितान्। भृगुम्बबन्धमणिमान् वीरभद्रः प्रजापतिं चण्डीशः पूषणं देवं भगं नन्दीश्वरो ग्रहीत्। सर्व एव ऋत्विजो दृष्ट्वा सदस्याः सदिवौकसः तैरर्द्यमानाः सुभृशं ग्रावभिर्नैकधाद्रवन्। जुह्वतः स्रुवहस्तस्य श्मश्रूणि भगवान् भवः भृगोर्लुलुञ्जे सदसि यो हसत् श्मश्रुदर्शयन्। भगस्य नेत्रे भगवान् पातितस्य रुषा भुवि उज्जहार सदस्थोक्ष्णा। यशपन्दमसूसुचत् पूष्णश्चापातयद्दन्तान् कालिङ्गस्य यथा बल शप्यमाने गरिमणि यो हसद्दर्शयन् दतः। आक्रम्योरसि दक्षस्य शितधारेण हेतिना छिन्दन्नपि तदुद्धर्तुं नाशक्नोत् त्र्यम्बकस्तदा। शस्त्रैरस्त्रान्युतैरेवम् अनिर्भिन्नत्वजं हरः विस्मयं परमापन्नो दध्यौ पशुपतिश्चिरम्।
दृष्ट्वा सम्यपनं योगं पशूनां सपतिर्मखे यजमान पशोः कस्य कायात्तेनाहरच्छिरः साधुवादस्तदा तेषां कर्मतत्त्वस्य शंसतां भूतप्रेतपिशाचानाम् अन्येषां तद्विपर्ययः जुहावैतच्छिरस्तस्मिन् दक्षिणाग्नावमर्शितः तद्देव यजनं दद्ध्वा प्रातिष्ठद्गुह्यकालयं श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे चतुर्थस्कन्धे दक्षयज्ञविध्वंसो नाम पञ्चमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द गोविन्द।